எல்லாருமே உங்களுடைய கோத்திரம், நாமதேய நட்சத்திரம், குடும்பத்தில் எல்லாருடைய நாமதேய நட்சத்திரம் మనసులో ஒரு வாட்டி సంకల్పత பண்ணுங்கோ. సంకల్ప విధానం తెలిసిన వారు సంకల్పాన్ని ఆచరించండి. సంకల్ప విధానం రానివారు అమ్మవారిని స్వామివారిని ప్రార్థన చేయండి. సంకల్ప విధానం தெரிஞ்சவா సంకల్పத்தை பண்ணுங்கோ. సంకల్ప విధానం தெரியாதவா தாயாரையும் பெருமாளையும் பிரார்த்தனை பண்ணுங்கோ. सर्वेषां भक्तजनानां क्षेमस्थैर्य विजयवीर्य अभय आयुरारोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्मार्थ काम्यमोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थं मनोवाञ्छता फलसिद्ध्यर्थं राजद्वारे सर्वकार्य अनुकूलता सिद्ध्यर्थम आरोग्य दृढ़गात्र वज्र शरीराभिवृद्ध्यर्थम लोकक्षेमार्थम श्री पद्मावती श्रीनिवास कृपाकटाक्ष सिद्ध्यर्थम कल्याण महोत्सवम आचार्य मुखेन अद्य करिष्ये सर्वं श्री वेंकटेशार्पणमस्तु. गोविंदा.
सुपुरातुमा पुनन्तु मा देवजनाः पुनन्तु मनबोधिया पुनन्तु विश्व आजवः जातवेदः पवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवतीज्यते अग्ने कृत्वा क्रतुकं वृणो यत्ते पवित्रमर्चिषि अग्ने विचसवन्तरा ब्रह्मतेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुरति देव्यागात् यस्यैवक्वीस्तनवो वीतपृष्ठाः तजामदन्तस्तथमाज्येषु वयज्ञस्यामपतयोरगीणां वैश्वानरोऽस्मिभिर्मा पुनातु वातः प्राणेनेशिरोमयो भूः द्यावा पृथिवीपकसापयोभिः ऋतावरीगच्चिजे मा पुनीतां मृगद्भिः सवितस्त्रिभिः परिशिष्टैर्देववन्वभिः अग्ने दक्षैः पुनाहि मा येन देवा अपुनत येनापो दिव्यङ्गसः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति त्रिभिः सम्भृतकोरसं सर्वकोशभूतमस्नाति परितं मातरिस्वना पावमानीर्यो अध्येति त्रिभिः सम्भृतकोरसं तस्मै सरस्वती दुहे क्षीरकोशर्पिर्मधूतकं पावमानी स्वस्तिगनीः सुविधाहि भगस्वतीः त्रिभिः सम्भृतो रसः ब्राह्मणेष्वमृतमोहितं पावमानीत्यसन्तुनः इमल्लोकमथो अमुं कामान् समर्थयन्तुनः देवीर्देवैः समाभृताः पावमानी स्वस्तिगनीः सुदुघाघीघृतश्च्युतः त्रिभिः सम्भृतो रसः ब्राह्मणेष्वमृतमोहितं येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यामकं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्द्रस्तु नीति सह मा पुनातो सोमस्वस्त्यावरुणः समीच्या यमो राजा प्रवृणाभिः पुनातु मा जातवेदामोर्तिकञ्चा पुनातु भूर्भुवः सुवः तत्संयोरावृणीमहे दातुं यज्ञाय दातुं यज्ञपतगे दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं सन्नो अस्तु द्विपदे सञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः।
छन्दागंसि एतस्यामिष्ट्याम् अनोच्चानेत्यनोच्चानेति आहुः दृष्टभावै एतद् वीर्यम् यद् करुद् उष्णिहा जगत्यै यद् उष्णिः ककुभामित्युष्णिः ककुभो अन्वाहेत्यनु तेन एव सर्वाणि छन्दागंसि अवेति रुद्धेः गायत्री वै एषा यद् उष्णिहा यानि चत्वारि अधीति अक्षराणि पुष्पादैति चतुः पादः पशवः यथा प्रोडासे प्रोडासः तत् यत् अधीति अक्षराणि यत् जगत्या परिदध्यादिति परिदध्यात् अन्तं यज्ञं गमयेत् दृष्टभा परिति दधाति इन्द्रियां वै वीर्यं दृष्टक इन्द्रिये एव वीर्ये यज्ञं प्रतीति स्थापयति न अन्तं गमयति अग्ने पाजिनाद्रि सदस्येति सदा साः इति त्रिवत्ये चित्रीवत्याः परीति ददाति सरूपत्वायेति सरूपात्वाय सर्वः वै एषः यज्ञः यत् त्रैषादिबीजौ कामाय कामायेति कामाय कामाय प्रेति युज्यते सर्वेभ्यः हि कामेभ्यः यज्ञः प्रकृष्यत प्रायुज्यते त्रिधादिबीजेन यजेत अभिचरन्नित्यभिचरन् सर्वः वै एषः यज्ञः यत् त्रैधातवीयं सर्वेण एव यज्ञेन अभीते चरते शृणुते एव येनम् एतया एव यजेत अभिचर्यमाण इत्यभिचर्यमाणः सर्वः वै एषः यज्ञः यत् त्रैधातवीयं सर्वेण एव यज्ञेन यजते येन येनम् अभिचरन्नित्यभिचरन् शृणुते एतया एव सहस्रेण यक्ष्यमाणः प्रजातमिति राजातम् एव केटते ददाति एतया एव यजेत सहस्रेण ईजानः अन्तं वै एकः पशूनां यच्छति यः सहस्रेण यजते प्रजापतिः खलु वै पशून् असृजता तान् त्रैधातवीयेन एव सृजता यः एवं विद्वान् त्रैधातवीयेन पशुकाम इति पशुकामः यजते यस्मात् एव योनेः प्रजापतिरिति प्रजापतिः पशून् प्रजा इति प्रजाः असृजता तस्मात् एव येनान् सृजते उपेति येनम् उत्तरं तदुत्तरं सहस्रं नवति देवताभ्यः वै एषः येति यः यक्ष्ये इति उक्त्वा न यजते त्रैधातवीयेन सर्वः वै एषः यज्ञः यत् त्रैधातवीयं सर्वेण एव यज्ञेन यजते न देवताभ्यः येति दृश्यते द्वादशकपाल इति द्वादशकपालः प्रोडासः भवति ते त्रयः चतुष्कपाला इति चतुः कपालाः दृश्यमृद्धत्वायेति दृश्यमृद्धात्वाय त्रयः प्रोडासाः भवन्ति त्रयः लोकाः तेषां लोकानाम् आप्यै उत्तर उत्तर इत्युत्तरः उत्तरः जायाने भवति एवं हि मे लोकाः यवमयगिरिवमयः मध्ये एतदेवै अन्तरिक्षस्य रूपां समृद्ध्या इति समृद्धिः सर्वेषाम् अभिगमयन् नित्यभिगमयन् अवेति यदि अशम्बत्कारमित्यशम्बटे हिरण्यं ददाति तेजः एव अवेति रुन्धे दार्प्यां ददाति वसोन एव अवेति रुन्धे धेनं ददाति आदृत्याः एव अवेति रुन्धे साम्ना वै एषः वर्णः यत् हिरण्यं यजुषां दार्प्यम् उत्थामदानामित्युक्थ मदानां धेनुः एव सर्वान् वर्णान् अवेति रुन्धे त्वष्टा हतपुत्र इति हतापुत्रः इन्द्रम् सोमं येति आहरते तस्मिन् इन्द्रः वहवमित्युगाहवम् ऐक्षत तं न वेति अक्वयता पुत्रां मे अवधिः इति
साहायज्ञवेषसमिति यज्ञावेषसं कृत्वा प्रासहेति प्रासः सोमम् अभिपते तस्यायते अत्यशिष्यतेत्यति तदेत्वष्टा आहवनीयमित्याहवनीयम् उपवेति अवर्तयते स्वाहा वर्धस्व इति सायावत् ऊर्ध्वः परा विध्यति बला विध्यति तावति त्वयाम् एवावीति अरमत यदि वा तावत् आसीत् यदि वा तावत् अधीति अग्नेः आसीत् सः भवन् अग्निर्वावित्यग्नि सोमौ अभिसमिति अभवत् सः इषुमात्रमिति विश्वं अवर्धत सः इमान् लोकान् अवृणोते यदि इमान् लोकान् अवृणोते तद् वृत्रस्य तस्मात् इन्द्रः विभेदे अभीति त्वष्टा तस्मै त्वष्टा वज्रम् असञ्जते तपः सा वज्रः आसीत् यन्तमित्यतो यन्तम् न अशक्नोत् अथ वै तर्हि विष्णुः आसीत् सः अब्रवीत् विष्णुः येति इदं येति हरिष्यावः येन अयम् इदम् इति त्रेधा आत्मानं विनीति अधत्ता पृथिव्याम् अन्तरिक्षे तृतीयां दिवि तृतीयाम् अभिपर्यावर्तादित्यभिपर्यावर्तात् देहि अभिभेदयते तृतीयाम् आसीत् तेन इन्द्रः वज्रम् उदिति अयच्छत् विष्णुनस्थित इति विष्णु सा ब्रवीत् मामे प्रेतिः अस्ति वै इदं मयि वीर्यं तत् ते प्रेतिरास्यामि इति तत् अस्मै प्रेति अयच्छत् इति तद् विष्णवे अधिप्रेति अयच्छत् तद् विष्णुः प्रतीति अगृह्णात् अस्मासु इन्द्रियां ददातु इति यत् अन्तरिक्षे आसीत् तेन इन्द्रः वज्रम् उदिति अयच्छत् विष्णुनुस्थित इति विष्णु अनुस्थितः अब्रवीत् मामे प्रेतिः अस्ति वै इदं मयि वीर्यं तत् ते प्रेति दास्यामि इति तत् अस्मै प्रेति अयच्छत् तत् प्रतीति अगृह्णात् द्विमाधाः इति तद् विष्णवे अधिप्रेति अयच्छते तद् विष्णुः प्रतीति अगृह्णात् अस्मासु इन्द्रियां ददातु इति यत् दिवि तृतीयाम् आसीत् तेन इन्द्रः वज्रम् उदिति अयच्छते इति विष्णु अनुस्थितः सः अब्रवीत् मामे प्रेतिः येन इदम् अस्मि तत् ते प्रेति दास्यामि इति इति अब्रवीत् सन्धामिति संधां तु समिति दधावहै त्वाम् एव प्रेति विशामि इति यत् मां प्रविशेरिति प्राविशेः किं मा भुञ्जाः इति अब्रवीत् त्वाम् एव इन्धिया तव त्वां प्रेति विषेयम् इति अब्रवीत् तां वृत्रः प्रेति अविशते उदरं वै वृत्रः क्षुत् खलु वै मनुष्यस्य भ्रातृव्यः यः एव वेदाहन्ति क्षुधं भ्रातृव्यां तद् अस्मै प्रेति अयच्छत् तत् प्रतीति अगृह्णात् त्रिः महाधाः इति तद् विष्णवे अधिप्रेति अयच्छत् तद् विष्णुः प्रतीति अगृह्णात् अस्मासु इन्द्रियां ददातु इति यत् त्रिः प्रेति अयच्छत् त्रिः प्रत्यगृह्णादिति प्रति तत् धातोरिति त्रिधातोः त्रिधातुत्वमिति त्रिधातुत्वं यत् विष्णोः अन्वतिष्ठतेत्यनो अधिष्ठता विष्णवे अधिप्रेति अयच्छत् तस्मात् ऐन्द्रा वैष्णवमित्यैन्द्रा वैष्णवं हविः भवति यत् वै इदं किं च
तत् प्रेति अयच्छते ऋचः सामानि यजोगंषि सहस्रं वै अस्मै तत् प्रेति अयच्छते तस्मात् सहस्रदक्षिणमिति दक्षिणं देवाः वै राजन्यात् जायमानात् एव सन्तं नाम्ना वेति ॐ भन्ने सा वै एषा वो दैत्यपौत्रः जायते यदे राजन्यः एषानपौत्रः जायेता वृत्रान् घ्नचरेयं कामयेता राजन्यम् अनपौत्रः जायेता वृत्रान् घ्नचरेते इति तस्मै ऐन्द्रावार्हस्वत्यमितीन्द्रावार्हस्वत्यं चरं निरदेवपेते ऐन्द्रा वै राजन्यः ब्रह्मणा एव येनं दाम्नः मुञ्चति हिरण्मयं दाम दक्षिणा साक्षादिति साक्षात् एव येनं दाम्नः मुञ्चति नवो नव इति नवः भवति जायमानः केतुः उषसां येति अग्रे भागं देवेभ्यः विदित् आयन्नित्यायन् प्रेति चन्द्रमाः तिरति दीर्घम् आयुः आदित्याः आप्याययन्ति अक्षितम् अक्षितयः पिबन्ति तेन नः राजा वरुणः बृहस्पतिः येति व्यायेन्द्रो भुवनस्य प्राच्यां दिशि त्वम् इन्द्रासि राजा उदादीच्छां वृत्रहन्निति वृत्राहन्ने वृत्रहेति वृत्राः असि यत्रायन्ति शोच्याः तते के दक्षिणतः वृषभः येधि हव्यः इन्द्रः जयाति न परेति जयातैः अधिराज इत्यधि राजः राजस्विति राजसो राजयाति विश्वाः हि भूयाः वृतनाः अभिष्टिः उपसत्य इत्युपसत्यः नमस्यः यथा असत् अस्य इत् एव प्रेतिरिचे महित्वमिति महित्वम् दिवः पृथिव्याः परिति अन्तरिक्षात् स्वराडिति स्वराट् इन्द्रः एति विश्वगोत्त इति विश्वगोत्तः स्वरिः अमत्रः वक्षे रणायाभिदित्वा सूराणो नुमः इव धेनवः ईशानम्
जगतः सुभद्रशक्ति इंद्रादस्सुरः त्वाम् इति अवामहे साता वाजस्य कारवः त्वाम् रुद्रेषु इन्द्रासत्पतिमिति सते नरः त्वाम् काष्ठासु अर्वतः यत् जावः इन्द्रादे सदाम् भूमिः वज्रन्ने सहस्रम् सूर्याः अन्वितेन जातम् अष्टादशि इति पिबा सोमम् इन्द्रामन्दतो त्वाय ते सुषावा हर्यस्वेति हरि अश्वा अद्रिः सोतुः बाहुभ्यामिति बाहोभ्याम् श्रूयत इति सूयतः न अर्वा रेवतीः सधमाद इति सधमादः इन्द्रे सन्तो तुविवाजा इति तुवि वाजाः क्षमन्तायाभिमदे मामुदिति सुचयः तव वीति ज्योतिषा उदिति ऊत्यम् जातवेदसमिति जाता सप्त त्वा हरिता रथे वहन्ति देवासूर्यमिति शोचिः केशम् विचक्षणेति विचक्षणा चित्रम् देवानामुदिति अगाते अनेकम् चक्षुः मित्रस्य वरुणस्य अग्नेः येति द्यावा पृथिवी इति द्यावा पृथिवी अन्तरिक्षम् सूर्यः आत्मा जगतः तस्थुषः च विश्वे देवाः पृथ इत्यर्थ पृथः ऋतुभिरित्यर्तो हवनश्रुत इति हवनश्रुतः जुषन्ताम् युज्यम् वयः विश्वे देवाः शृणुत इमम् हवम् मे ये अन्तरिक्षे ये उपेति द्यवि स ये अग्निजिह्वा इत्यग्नि उत आसद्य अस्मिन् बर्हिषि मादयध्वम् विश्वरो वैति विश्वारो वै त्वाष्ट्रः पुरोहित इति पुरः देवानाम् आसीत् श्रियः असुराणाम् दस्य त्रीणि सोमपानमिति सोमापानम् सुरापानमिति सुरापानम् नादनमित्यन्नादनम् सा प्रत्यक्षमिति प्रति देवेभ्यः भागम् अवदते परोक्षमिति परः अक्षम् असुरेभ्यः सर्वस्मै वै प्रत्यक्षमिति प्रति अक्षम् भागम् वदन्ति यस्मै एव परोक्षमिति परः अक्षम् वदन्ति तस्य भागः उदिता तस्मात् इन्द्रः अभिभेदे वै राष्ट्रम् इति पर्यावर्तयतीति परि आवर्तयतीति तस्य वज्रम् आदायेत्यादाय शीर्षाणि अच्छिनत् यत् सोमपानमिति सोमापानम् आसीत् सः कपिञ्जलः अभवत् यत् सुरापानमिति सुरापानम् सः कलविङ्गागतमित्यन्नादनम् सा दिक्तिरिः तस्य अञ्जलिना ब्रह्महत्यामिति ब्रह्महत्याम् उपेति अगृह्णात् ताम् संवत्सरमिति स वत्सरम् अभिभातम् भूतानि अभीति अक्रोशन्ने ब्रह्मान्निति ब्रह्माहन्न इति सा पृथिवी उपेति असीदते अस्यै ब्रह्महत्याया इति ब्रह्महत्यायै तृतीयम् प्रतीति गृहाण इति सा अब्रवीत् वरम् वृणैः खाता परा भविष्यन्तीति परा भविष्यन्ति मन्ये तदा मा परेति भुवम् इति पुराते संवत्सरादिति संवत्सरात् अवीति रोहात् इति अब्रवीत् तस्मात् पुरा संवत्सरादिति संवत्सरात् पृथिव्यै घाता अवीति रोहति वारे व्रतमिति वारे व्रतम् हि अस्यै तृतीया ब्रह्महत्याया इति ब्रह्महत्यायै व्रतीति अगृह्णात् तत् स्वकृतमिति स्वकृतम् इरिणा अभवत् तस्मात् आहिताग्निरित्याहिता अग्निः श्रद्धा देव इति श्रद्धा स्वकृत इति स्वकृते इरिणे न अवेति ब्रह्महत्याया इति ब्रह्म हत्यायै
एषः वर्णः सा वनस्पतीन् उवेति अस्यै ब्रह्महत्याय इति ब्रह्महत्यायै तृतीयं प्रतीति गृह्णीत इति ते अब्रुवन् वरं वृणामहे वृक्णात् भविष्यन्तः मन्यामहे तथा मा वरेति भूमा इति आव्रश्चनादित्या आव्रश्चनादेवः भूयागुंसः इति अब्रवीत् तस्मात् आव्रश्चनादित्या आव्रश्चनाद् वृक्षाणां भूयागुंसः उदिति तिष्ठन्ति वारे व्रतमिति वारे व्रतमो हि येषां तृतीयां ब्रह्महत्याया इति ब्रह्महत्यायै प्रतीति अगृह्णन् सः निर्यास इति निःयासः तस्मात् निर्यासस्येति निःयासस्य न आस्यं ब्रह्महत्याया इति ब्रह्मा हि एषः वर्णः अथो इति खलु यः एव लोहितः यः आव्रश्चनादित्या प्रश्चनात् निर्येषतीति निःयेषति तस्य न आस्यं कामं अन्यस्य सः श्रीशकंसादमिति स्त्रीशकंसादम् उवेति असीदते अस्यै ब्रह्महत्याया इति ब्रह्म तृतीयं प्रतीति गृह्णीत इति ताः अब्रुवन् वरं वृणामहे ऋत्विजात् प्रजामिति प्राजा विन्दामहे कामं येति विजनितो समिति भवामा इति तस्मात् स्त्रियः प्रजामिति राजां विन्दन्ते कामं येति विजनितो समिति भवन्ति वारे व्रतमिति वारे हि आसां तृतीयं ब्रह्महत्याया इति ब्रह्महत्यायै प्रतीति अगृह्णन् सा मलवद्वासा इति मलवते वासाः अभवत् तस्मात् मलवद्वाससेति मलवते वाससा न समिति वदेत न सः आसीत् न अस्याः अन्नम् अद्याते ब्रह्महत्याया इति ब्रह्महत्यायै एषा वर्णम् प्रतिमुच्येति प्रतिमुच्य आस्ते अथो इति खलु आहुः अभ्यञ्जनमित्यभि अञ्जनं वा स्त्रियाः अन्नम् अभ्यञ्जनमित्यभि अञ्जनम् एव न प्रतिगृह्यमिति प्रतिगृह्यम् कामम् अन्यत् इति यां मलवद्वाससमिति मलवते वाससं सम्भवन्तीति भवन्ति यः ततः जायते सः अभिशस्त इत्यभियाम् अरण्ये तस्यै स्तेनः यां पराचीं तस्यै क्रीतमुखीति क्रीतमुखी अवगल्भ इत्यवगल्भः या स्नाति तस्याः या अभ्यङ्क्त इत्यभिअङ्क्ते तस्यै दुश्चर्मेति दुःचर्मा या प्रलिखत इति प्रलिखते तस्यै घनते अपमारीत्या आङ्कैत्या आङ्क्ते तस्यै कानः या ततः धावते तस्यै स्यावदन्निति स्यावदन् या नखानि निगन्दत इति निगन्दते तस्यै गुणखी या कृणत्ति तस्यै ग्रीवः या रज्जुं सृजति तस्याः इत्युतो बन्धुकः या पर्णेन पिबति तस्याः इत्युतो मादुकः या गर्वेण पिबति तस्यै गर्वः तिस्रः रात्रिः व्रतम् सरेते अञ्जलिना वा पिबेत अखर्वेण वा पात्रेण प्रजाया इति प्रजायै गोपीछाया त्वष्टा हतपुत्र इति हतपुत्रः वीन्द्रमिति सोमं येति अहरते तस्मिन् इन्द्रः उपहवमित्युपहवम् ऐच्छता तं न उपेति अह्वयता पुत्रं मे अवधिः इति सः भेषजं कृत्वा प्रासहेति प्रासः सोमम् अपिबते तस्य यत् अत्यशिष्यतेत्यति तदे त्वष्टा आहवनीयमित्या आहवनीयम् उपाप्रेति
स्वाहा इन्द्रशत्रुरितीन्द्रशत्रुः वर्धस्व इति यत् अवर्तयते तत् वृत्रस्य यत् अब्रवीत् स्वाहा इन्द्रशत्रुरितीन्द्रशत्रुः वर्धस्व इति तस्मात् अस्य इन्द्रः शत्रुः अभवत् सः सम्भवन्निति सम्भवन् अग्निरो भाविष्यति सोमः अधीतमिति अभवते सः इषुमात्रम् विश्वम् अवर्धत स इमान् लोकान् अवृणोत् यद् इमान् लोकान् अवृणात् तद् वृत्रस्य वृत्रत्वमिति वृत्रत्वम् तस्मात् इन्द्रः अभिभेदे सः प्रजापतिमिति प्रजापतिः उपेति अधावत् शत्रो मे अजनि इति तस्मै वज्रम् शिक्वा प्रेते अयच्छेदेन जहि इति तेन अभिति आयत तौ अब्रूता अग्नि सोमावित्यग्नि सोमो मा श्रेयो वसीय आयत् सम्भूतं भूतं चित्रकेतप्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानादवग्रस्तवन्नभितवन् रोचनो रोचमानः शोभनः शोभमान कल्याणः ఇదే పెండ్లి లగ్న వేళ ఇంటికి నీకు ఇదే పెండ్లి లగ్న వేళ ఇంటికి నీకు సుదతి మోవి చిగుళ్ళు శోభన పత్రికలు ఇదే పెండ్లి లగ్న వేళ ఇంటికి నీకు సుదతి మోవి చిగుళ్ళు శోభన పత్రికలు ఇదే పెండ్లి లగ్న వేళ ఇంటికి నీకు
తొయ్యలి చూచిన చూపు తుమ్మిద పేరంటాళ్ళు నెయ్యమునానవే నీకు నివాళ్ళు తొయ్యలి చూచిన చూపు తుమ్మిద పేరంటాండు నెయ్యమునానవే నీకు నివాళ్ళు వయ్యదలో చన్నులు పరగబూజగుండలు వయ్యదలో చన్నులు పరగబూజగుండలు నీ అడకంతకవే నిమ్మ పళ్ళు ఇదే పెండ్లి లగ్న వేళ ఇంటికి నీకు సుదతి మోవి చిగుళ్ళు శోభన పత్రికలు ఇదే పెండ్లి లగ్న వేళ ఇంటికి నీకు విననవ్వు జిగి నీకు తలబాలు చెలియన్నవు విననవ్వు జిగి నీకు తలబాలు చెలగి భూవాన కవి చిలుపాలు చెలియన్నవు విననవ్వు జిగి నీకు తలబాలు చెలగి భూవాన కవి చిలుపాలు పలుకుల సరసాలు బహుమంగళాష్టకాలు పలుకుల సరసాలు బహుమంగళాష్టకాలు మలసియవి మదన మౌత్రాలు ఇదే పెండ్లి లగ్న వేళ ఇంటికి నీకు సుదతి మోవి చిగుళ్ళు శోభన పత్రికలు ఇదే పెండ్లి లగ్న వేళ ఇంటికి నీకు వనిత కాగిలి నీకు వాటపు పెండ్లి తవిక దినమునదే దోమ తెర మాంసము వనిత కాగిలి నీకు వాటపు పెండ్లి తవిక దినమునదే దోమ తెర మాంసము వినయపు రతులు శ్రీ వెంకటేశ ఇద్దరికి వినయపు రతులు శ్రీ వెంకటేశ ఇద్దరికి కనుగొననవి మీకు కంకణదారాలు కనుగొననవి మీకు కంకణదారాలు ఇదే పెండ్లి లగ్న వేళ ఇంటికి నీకు సుదతి మోవిచి
अभियेति इदम् इति तौ भागधेयमिति भागाधेयम् ऐच्छेताम् ताभ्याम् यदम् अग्निरोमीयमित्यग्नि स्वामीयम् एकादशकपालमित्येकादशकपालम् पूर्णमास इति पूर्णमासे प्रेति अयच्छते तौ अब्रूताम् अभीति सन्दक्तामिति सन्दक्तौ वै स्वाहा शक्नुवा ऐतुमित्या हेतुम् इति सः इन्द्रः आत्मनः शीतरोराविति शीतरोरौ अजनयते तते शीतरोरयोरिति शीतरोरयोः जन्मायाः एवम् शीतरोरयोरिति शीतरोरयोः जन्मा वेदनायेनम् शीतरोराविति शीतरोरौ अतः ताभ्याम् येनम् अभीति अनयते तस्मात् जञ्जभ्यमानात् अग्निशोमावित्यग्नि प्राणाविधि प्राणापानौ वै येनम् तत् अजहिताः प्राण इति प्राणः दक्षः अपान इत्यपानः क्रतुः तस्मात् जञ्जभ्यमानः ब्रूयात् मयि दक्षक्रतु इति दक्षक्रतु इति प्राणापानाविधि प्राणापानौ एव आत्मन् दत्ते सर्वम् आयुः येति सः देवताः वृत्रात् निरोहेति निहोयावार्तहविः पूर्णमास इति पूर्णमासे निरति अवपदे ग्रन्थि वै येनम् पूर्णमास इति पूर्णाहुतिमुत्तमान् जुहोति सर्वमेवाप्नोति अथोऽयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा। ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి కన్నె నీ రాశి కూటమి గలిగిన రాశి ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి కన్నె నీ రాశి కూటమి గలిగిన రాశి కుంభముల కొమ్మకును కుంభరాశి చెలగు హరి మధ్యకును సింహరాశి ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి కన్నె నీ రాశి కూటమి గలిగిన రాశి మకర రాశి కన్నె పాయపు సతికి కన్నె రాశి చిన్ని మకరాంతపు పై ఎద చేడకు మకర రాశి కన్నె పాయపు సతికి కన్నె రాశి వన్నెమై పైడి తుల
దూగు వనితకు తులారాశి తిన్నని వాడి గోళ్ళ సతికి వృశ్చక రాశి ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి కన్యని రాశి కూటమి గలిగిన రాశి వృషభరాశి గామిడి గుట్టు మాటల సతి కర్కాటక రాశి ఆముకొను నొరపుల మెరయు అతివకు వృషభరాశి గామిడి గుట్టు మాటల సతి కర్కాటక రాశి కోమల పూచి గురుమోవి కోమలికి మేషరాశి ప్రేమ వెంకటపతి గలిసే ప్రియ మిథునపు రాశి పూచి గురుమోవి కోమలికి మేషరాశి ప్రేమ వెంకటపతి గలిసే ప్రియ మిథునపు రాశి ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి కన్యని రాశి కూటమి గలిగిన రాశి ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి కన్యని రాశి కూటమి గలిగిన రాశి
प्रमोदनाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद। प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ।